సుప్రీం ది హిందూ వరల్డ్ తెలుగు యూట్యూబ్ ఛానల్ ని సబ్స్క్రైబ్ చేయండి, నోటిఫికేషన్స్ ముందుగా రావడానికి బెల్ ఐకాన్ ప్రెస్ చేయండి. गणपतिं गणपतिं त्वा त्वा गणपतिगुं हवामहे हवामहे गणपतिं त्वा त्वा गणपतिगुं हवामहे गणपतिगुं हवामहे हवामहे गणपतिं गणपतिगुं हवामहे कविं कविगुं हवामहे गणपतिं गणपतिगुं हवामहे कविं गणपतिमिति गणपतिं हवामहे कविं कविगुं हवामहे हवामहे कविं कवीनां कवीनां कविगुं हवामहे हवामहे कविं कवीनां कविं कवीनां कवीनां कविं कविं कवीनामुपमश्रवस्तममुपमश्रवस्तमं कवीना कविं कविं कवीनामुपमश्रवस्तमम् कवीनामुपमश्रवस्तममुपमश्रवस्तमं कवीनां कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठ राजम् ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणस्पत आपते ब्रह्मणो ब्रह्मणस्पत पत आपते पत आनो न आपते पत आनः आनो न आनः शृण्वन् शृण्वन् न आनः शृण्वन् न शृण्वन् शृण्वन्नो न शृण्वन्नोतिभिरोतिभिः शृण्वन्नो न शृण्वन्नोतिभिः शृण्वन्नोतिभिरोतिभिः शृण्वन् शृण्वन्नोतिभिः सीद सीदोतिभिः शृण्वन् शृण्वन्नोतिभिः सीद ओतिभिः सीद सीदोतिभिरोतिभिः सीद साधनगुं साधनगुं सीदोतिभिरोतिभिः सीद साधनम् ओतिभिरित्योतिभिः सीद साधनगुं साधनगुं सीद सीद साधनम् साधनमिति साधनम् ॐ शान्ति शान्ति शान्तिः।